दर्शनात् तव गोविन्दा नाधिकं वर्तते हरे त्वां वदन्ति सुराध्यक्षं वेदवेद्यं पुरातनं मुनयो मनुजश्रेष्ठाः तच्छ्रुत्वाहमिहागतः स्वामिन् पुराणपुरुषोत्तमा अप्राकृतशरीरोऽसि लीलामानुषविग्रहः त्वामेव सृष्टिकरणे पालने हरणे हरे कारणं प्रकृतेर्योनिं वदन्ति च मनीषिणः जगदे कार्णवं कृत्वा भवाने च जीवकोटिधनं देवा जठरे परिपूरयन् क्रीडते मया सार्धं रमणीयाङ्गविश्रमः सहस्रशीषाः पुरुषः सहस्राक्षः सहस्रावात् त्वन्मुखा विप्रनिचयो बाहुभ्यां क्षत्रमण्डलम् ऊरुभ्यामभवन् वैश्याः पद्भ्याः शूद्राः प्रकीर्तिताः प्रभुस्त्वं सर्वलोकानाम् देवानामपि योगिना हन्तसृष्टिकरस्त्वं हि बहिःसृष्टिकरो भवान् नमः श्रीवेङ्कटेशाय नमो ब्रह्मोदराय च नमो नाथाय कान्ताय रमाय पुण्यमूर्तये नमः शान्ताय कृष्णाय नमस्तेऽद्भुतकर्मणे अप्राकृतशरीराय श्रीनिवासाय ते नमः अनन्तमूर्तये नित्यं अनन्तशिरसे नमः अनन्तबाहवे श्रीमल् अनन्ताय नमो नमः शरीसृपगिरीशाया परब्रह्मन् नमो नमः इति स्तुत्वा श्रीनिवासं कमनीयकलेवरं राजेन्द्रो राजेन्द्ररणकोविदः स्तोत्रेणानेन सुप्रीता स्तोण्डमानकृतेन च सन्तुष्टप्राह गोविन्दः श्रीमन्तं राजसत्तमं राजन्नलमलं स्तोत्रं कृतं परमपावनौ अनेन स्तव राजेन मामर्चन्ति च ये जनाः तेषां तु मम सालोक्यं भविष्यति न संशयः दर्शनात् गोविन्दा नाधिकं वर्तते हरे ं वदन्ति सुराध्यक्षं वेदवेद्यं पुरातनं मुनयो मनुजश्रेष्ठाः तच्छ्रुत्वाहमिहागतः स्वामिन्न च्युत गोविन्द पुराणपुरुषोत्तमा अप्राकृतशरीरोऽसि लीलामानुषविग्रहः त्वामेव सृष्टिकरणे पालने हरणे हरे कारणं प्रकृतेर्योनिं वदन्ति च मनीषिणः जगदे कार्णवं कृत्वा भवानेकत्वमाप्य च जीवकोटिधनं देवा, जठरे परिपूरयन् क्रीडते रमया सार्धं रमणीयाङ्गविश्रमः सहस्रशीर्षाः पुरुषः सहस्राक्षः सहस्रापात् त्वन्मुखा विप्रनिचयो बाहुभ्यां क्षत्रमण्डलम् ऊरुभ्यामभवन् वैश्याः पद्भ्याः शूद्राः प्रकीर्तिताः प्रभुस्त्वं सर्वलोकानां देवानामपि योगिना अन्तसृष्टिकरस्त्वं हि बहिसृष्टिकरो भवान् नमः श्रीवेङ्कटेशाय नमो ब्रह्मोदराय च नमो नाथाय कान्ताय रमाय पुण्यमूर्तये नमः शान्ताय कृष्णाय नमस्तेऽद्भुतकर्मणे अप्राकृतशरीराय श्रीनिवासाय ते नमः अनन्तमूर्तये नित्यं अनन्तशिरसे नमः अनन्तबाहवे श्रीमल् अनन्ताय नमो नमः शरीसृपगिरीशाय परब्रह्मन् नमो नमः इति स्तुत्वा श्रीनिवासं कमनीयकलेवरं विररामहाराज राजेन्द्रोरणकोविदः स्तोत्रेणानेन सुप्रीता स्तोडमानकृतेन च सन्तुष्टः प्राह गोविन्दः श्रीमन्तं राजसत्तमं राजन्नलमलं स्तोत्रं कृतं परमपावानौ अनेन स्तव राजेन मामर्चन्ति च ये जनाः तेषां तु मम सालोक्यं भविष्यति न संशयः दर्शनात् गोविन्दा नाधिकं वर्तते हरे त्वां वदन्ति वेदवेद्यं पुरातनं मुनयो मनुजश्रेष्ठाः तच्छ्रुत्वाहमिहागतः स्वामिन् न पुराणपुरुषोत्तमा अप्राकृतशरीरोऽसि लीलामानुषविग्रहः त्वामेव सृष्टिकरणे पालने हरणे हरे कारणं प्रकृतेर्योनिं वदन्ति च मनीषिणः कार्णवम् कृत्वा भवाने च जीवकोटिधनं देवा जठरे परिपूरय क्रीडते रमया सार्धं रमणीयाङ्गविश्रमः पुरुषः सहस्राचः सहस्रापात् त्वन्मुखाद्विप्रणिचयो बाहुभ्यां क्षत्रमण्डलम् ऊरुभ्यामभवन् वैश्याः पद्भ्याः शूद्राः प्रकीर्तिताः प्रभुस्त्वं सर्वलोकानां देवानामपि योगिना अन्तसृष्टिकरस्त्वं हि बहिसृष्टिकरो भवान् नमः श्रीवेङ्कटेशाय नमो ब्रह्मोदनाय च नमो नाथाय कान्ताय रमायाः पुण्यमूर्तये नमः शान्ताय कृष्णाय नमस्तेऽद्भुतकर्मणे अप्राकृतशरीराय श्रीनिवासाय ते नमः अनन्तमूर्तये नित्यं अनन्तशिरसे नमः अनन्तबाहवे श्रीमन् अनन्ताय नमो नमः शरीसृपगिरीशाया परब्रह्मन् नमो नमः इति स्तुत्वा श्रीनिवासं कमनीयकलेवरं विररामहाराज राजेन्द्रोरणकोविदः स्तोत्रेणानेन सुप्रीता स्तोडमानकृतेन च सन्तुष्टप्राह गोविन्दः श्रीमन्तं राजसत्तमं राजन्नलमलं स्तोत्रं कृतं परमपावनौ अनेन नस्तवराजेना राजेन मामर्चन्ति च ये जनाः तेषां तु मम सालोक्यं भविष्यति न संशयः दर्शनात् गोविन्दा नाधिकं वर्तते हरे त्वां वदन्ति वेदवेद्यं पुरातनं मुनयो मनुजश्रेष्ठाः तच्छ्रुत्वाहमिहागतः स्वामिन्नच्युत गोविन्द पुराणपुरुषोत्तमा अप्राकृतशरीरोऽसि लीलामानुषविग्रहः त्वामेव सृष्टिकरणे पालने हरणे हरे कारणं प्रकृतेर्योनिं वदन्ति च मनीषिणः कार्णवम् कृत्वा भवाने कत्वमाप्य च जीवकोटिधनं देवा जठरे परिपूरयन् क्रीडते रमयासार्धं, सार्धं रमणीयाङ्गविश्रमः सहस्रशीर्षाः पुरुषः सहस्राक्षः सहस्रापात् त्वन्मुखा विप्रनिचयो बाहुभ्यां क्षत्रमण्डलम् ऊरुभ्यामभवन् वैश्याः पद्भ्याः शूद्राः प्रकीर्तिताः प्रभुस्त्वं सर्वलोकानाम् देवानामपि योगिना अन्तसृष्टिकरस्त्वं हि बहिःसृष्टिकरो भवान् नमः श्रीवेङ्कटेशाय नमो ब्रह्मोदराय च नमो नाथाय कान्ताय रमाय पुण्यमूर्तये नमः शान्ताय कृष्णाय नमस्तेभुतकर्मणे अप्राकृतशरीराय श्रीनिवासाय ते नमः अनन्तमूर्तये नित्यं अनन्तशिरसे नमः अनन्तबाहवे श्रीमन् अनन्ताय नमो सरीसृपगिरीशाया परब्रह्मन् नमो नमः इति स्तुत्वा श्रीनिवासं कमनीयकलेवरं विररामहाराज राजेन्द्रोरणकोविदः स्तोत्रेणानेन सुप्रीता स्तोमानकृतेन च सन्तुष्टप्राह गोविन्दः श्रीमन्तं राजसत्तमं राजन्नलमलं स्तोत्रं कृतं परमपावनं। अनेन स्तव राजेन मामर्चन्ति च ये जनाः तेषां तु मम सालोक्यं भविष्यति न संशयः इति श्रीवेङ्कटाचलमाहात्म्ये तोण्डमानकृतं श्रीश्रीनिवासस्तुती सम्पूर्णौ